ओम श्री गणेशाय नमः। अथ श्री सूर्यस्तोत्र। नमस्ते ऋक्स्वरूपाय सामरूपाय ते नमः। यजुःस्वरूपरूपाय साम्नान्धामवते नमः। ज्ञानेकधामभूताय निर्धूततमसे नमः। शुद्धज्योतिः स्वरूपाय विशुद्धायामलात्मने। वरिष्ठाय वरेण्याय परस्मै परमात्मने। नमोऽखिलजगद्व्यापी स्वरूपायात्ममूर्तये। इदं स्तोत्रवरं रम्यं श्रोतव्यं श्रद्धया नरेः। शिष्यो भूत्वा समाधिस्थो दत्त्वा देयं गुरोरपि। न शून्यभूतः श्रोतव्यम् एतत्तु सफलं भवेत्। सर्वकारणभूताय निष्ठायै ज्ञानचेतसां नमः। सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं तथा दिनकृते नमः। शर्वरीहेतवे चैव सन्ध्याज्योत्स्नाकृते नमः। त्वं सर्वमेतद् भगवन् जगदुद्भमता त्वया। भ्रमत्याविद्धमखिलं ब्रह्माण्डं सचराचरम्। त्वदंशोभिरिदं स्पृष्टं सर्वं सज्जायते शुचिः। क्रियते त्वत्करैः स्पर्शान् जलादीनां पवित्रतां। होमदानादिको धर्मो नोपकाराय जायते। तावद्यावन्न संयोगी जगदेतत्त्वदंशुभिः। ऋचस्ते सकलाहेता यजुंषेतानि चान्यतः। सकलानि च सामानि निपतन्ति त्वदङ्गतः। ऋङ्मयस्त्वं जगन्नाथ त्वमेव च यजुर्मयः। यतः साममयश्चैव ततो नाथ त्रयीमयः। त्वमेव ब्रह्मणो रूपं परं चापरमेव च। मूर्तामूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः। निमेषकाष्ठदिमयः कालरूपः क्षयात्मकः। प्रसीद स्वेच्छया रूपं स्वतेजः शमनं कुरु। नमस्ते ऋक्स्वरूपाय सामरूपाय ते नमः। यजुःस्वरूपरूपाय साम्नान्धामवते नमः। ज्ञानेकधामभूताय निर्धूततमसे नमः। शुद्धज्योतिः स्वरूपाय विशुद्धायामलात्मने। वरिष्ठाय वरेण्याय परस्मै परमात्मने। नमोऽखिलजगद्व्यापी स्वरूपायात्ममूर्तये। इदं स्तोत्रवरं रम्यं श्रोतव्यं श्रद्धया नरेः। शिष्यो भूत्वा समाधिस्थो दत्त्वा देयं गुरोरपि। न शून्यभूतः श्रोतव्यम् एतत्तु सफलं भवेत्। सर्वकारणभूताय निष्ठायै ज्ञानचेतसां नमः। सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं तथा दिनकृते नमः। शर्वरीहेतवे चैव सन्ध्याज्योत्स्नाकृते नमः। त्वं सर्वमेतद् भगवन् जगदुद्भमता त्वया।
भ्रमत्याविद्धमखिलं ब्रह्माण्डं सचराचरं त्वदंशोभिरिदं स्पृष्टं सर्वं सज्जायते शुचिः क्रियते त्वत्करैः स्पर्शान् जलादीनां पवित्रतां होमदानादिको धर्मो नोपकाराय जायते तावद्यावन्न संयोगी जगदेतत्त्वदंशुभिः ऋचस्ते सकलाहेता यजुषेतानि चान्यतः सकलानि च सामानि निपतन्ति त्वदङ्गतः ऋङ्मयस्त्वं जगन्नाथ त्वमेव च यजुर्मयः यतः साममयश्चैव ततो नाथ त्रयीमयः त्वमेव ब्रह्मणो रूपं परं चापरमेव च मूर्तामूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः निमेषकाष्ठदिमयः कालरूपः शयात्मकः प्रसीद स्वेच्छया रूपं स्वतेजः शमनं कुरु नमस्ते ऋक्स्वरूपाय सामरूपाय ते नमः यजुःस्वरूपरूपाय साम्नान्धामवते नमः ज्ञानेकधामभूताय निर्धूततमसे नमः शुद्धज्योतिः स्वरूपाय विशुद्धायामलात्मने वरिष्ठाय वरेण्याय परस्मै परमात्मने नमोऽखिलजगद्व्यापी स्वरूपायात्ममूर्तये इदं स्तोत्रवरं रम्यं श्रोतव्यं श्रद्धया नरेः शिष्यो भूत्वा समाधिस्थो दत्त्वा देयं गुरोरपि न शून्यभूतः श्रोतव्यम् एतत्तु सफलं भवेत् सर्वकारणभूताय निष्ठायै ज्ञानचेतसां नमः सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं तथा दिनकृते नमः शर्वरीहेतवे चैव सन्ध्याज्योत्स्नाकृते नमः त्वं सर्वमेतद् भगवन् जगदुद्भमता त्वया भ्रमत्याविद्धमखिलं ब्रह्माण्डं सचराचरं त्वदंशोभिरिदं स्पृष्टं सर्वं सज्जायते शुचिः क्रियते त्वत्करैः स्पर्शान् जलादीनां पवित्रतां होमदानादिको धर्मो नोपकाराय जायते तावद्यावन्न संयोगी जगदेतत्त्वदंशुभिः ऋचस्ते सकलाहेता यजुषेतानि चान्यतः सकलानि च सामानि निपतन्ति त्वदङ्गतः ऋङ्मयस्त्वं जगन्नाथ त्वमेव च यजुर्मयः यतः साममयश्चैव ततो नाथ त्रयीमयः त्वमेव ब्रह्मणो रूपं परं चापरमेव च मूर्तामूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः निमेषकाष्ठदिमयः कालरूपः शयात्मकः प्रसीद स्वेच्छया रूपं स्वतेजः शमनं कुरु नमस्ते ऋक्स्वरूपाय सामरूपाय ते नमः यजुःस्वरूपरूपाय साम्नान्धामवते नमः
ज्ञानेकधामभूताय निर्धूततमसे नमः। शुद्धज्योतिः स्वरूपाय विशुद्धायामलात्मने वरिष्ठाय वरेण्याय परस्मै परमात्मने नमोऽखिल जगद्व्यापी स्वरूपायात्ममूर्तये। इदं स्तोत्रवरं रम्यं श्रोतव्यं श्रद्धया नरेः। शिष्यो भूत्वा समाधिस्थो दत्त्वा देयं गुरोरपि। न शून्यभूतः श्रोतव्यम् एतत्तु सफलं भवेत्। सर्वकारणभूताय निष्ठायै ज्ञानचेतसां नमः। सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं तथा दिनकृते नमः। शर्वरीहेतवे चैव सन्ध्याज्योत्स्नाकृते नमः। त्वं सर्वमेतद् भगवन् जगदुद्भमता त्वया भ्रमत्याविद्धमखिलं ब्रह्माण्डं सचराचरं त्वदंशोभिरिदं स्पृष्टं सर्वं सज्जायते शुचिः। क्रियते त्वत्करैः स्पर्शान् जलादीनां पवित्रतां होमदानादिको धर्मो नोपकाराय जायते। तावद्यावन्न संयोगी जगदेतत्त्वदंशुभिः ऋचस्ते सकलाहेता यजुषेतानि चान्यतः सकलानि च सामानि निपतन्ति त्वदङ्गतः। ऋङ्मयस्त्वं जगन्नाथ त्वमेव च यजुर्मयः यतः साममयश्चैव ततो नाथ त्रयीमयः। त्वमेव ब्रह्मणो रूपं परं चापरमेव च मूर्तामूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः निमेषकाष्ठदिमयः कालरूपः शयात्मकः। प्रसीद स्वेच्छया रूपं स्वतेजः शमनं कुरु। नमस्ते ऋक्स्वरूपाय सामरूपाय ते नमः। यजुःस्वरूपरूपाय साम्नान्धामवते नमः। ज्ञानेकधामभूताय निर्धूततमसे नमः। शुद्धज्योतिः स्वरूपाय विशुद्धायामलात्मने वरिष्ठाय वरेण्याय परस्मै परमात्मने नमोऽखिल जगद्व्यापी स्वरूपायात्ममूर्तये। इदं स्तोत्रवरं रम्यं श्रोतव्यं श्रद्धया नरेः। शिष्यो भूत्वा समाधिस्थो दत्त्वा देयं गुरोरपि। न शून्यभूतः श्रोतव्यम् एतत्तु सफलं भवेत्। सर्वकारणभूताय निष्ठायै ज्ञानचेतसां नमः। सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं तथा दिनकृते नमः। शर्वरीहेतवे चैव सन्ध्याज्योत्स्नाकृते नमः। त्वं सर्वमेतद् भगवन् जगदुद्भमता त्वया भ्रमत्याविद्धमखिलं ब्रह्माण्डं सचराचरं त्वदंशोभिरिदं स्पृष्टं सर्वं सज्जायते शुचिः। क्रियते त्वत्करैः स्पर्शान् जलादीनां पवित्रतां
होमदानादिको धर्मो नोपकाराय जायते। तावद्यावन्न संयोगी जगदेतत्त्वदंशुभिः ऋचस्ते सकलाहेता यजुषेतानि चान्यतः सकलानि च सामानि निपतन्ति त्वदङ्गतः। ऋङ्मयस्त्वं जगन्नाथ त्वमेव च यजुर्मयः यतः साममयश्चैव ततो नाथ त्रयीमयः। त्वमेव ब्रह्मणो रूपं परं चापरमेव च मूर्तामूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः निमेषकाष्ठदिमयः कालरूपः क्षयात्मकः। प्रसीद स्वेच्छया रूपं स्वतेजः शमनं कुरु। नमस्ते ऋक्ष्वरूपाय सामरूपाय ते नमः। यजुःस्वरूपरूपाय साम्नान्धामवते नमः। ज्ञानेकधामभूताय निरधूततमसे नमः। शुद्धज्योतिः स्वरूपाय विशुद्धायामलात्मने। वरिष्ठाय वरेण्याय परस्मै परमात्मने। नमोऽखिलजगद्व्यापी स्वरूपायात्ममूर्तये। इदं स्तोत्रवरं रम्यं श्रोतव्यं श्रद्धया नरेः। शिष्यो भूत्वा समाधिस्थो दत्त्वा देयं गुरोरपि। न शून्यभूतः श्रोतव्यम् एतत्तु सफलं भवेत्। सर्वकारणभूताय निष्ठायै ज्ञानचेतसां नमः। सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं तथा दिनकृते नमः। शर्वरीहेतवे चैव सन्ध्याज्योत्स्नाकृते नमः। त्वं सर्वमेतद् भगवन् जगदुद्भमता त्वया भ्रमत्याविद्धमखिलं ब्रह्माण्डं सचराचरं। त्वदंशोभिरिदं स्पृष्टं सर्वं सज्जायते शुचिः। क्रियते त्वत्करैः स्पर्शान् जलादीनां पवित्रतां। होमदानादिको धर्मो नोपकाराय जायते। तावद्यावन्न संयोगी जगदेतत्त्वदंशुभिः ऋचस्ते सकलाहेता यजुषेतानि चान्यतः सकलानि च सामानि निपतन्ति त्वदङ्गतः। ऋङ्मयस्त्वं जगन्नाथ त्वमेव च यजुर्मयः यतः साममयश्चैव ततो नाथ त्रयीमयः। त्वमेव ब्रह्मणो रूपं परं चापरमेव च मूर्तामूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः निमेषकाष्ठदिमयः कालरूपः क्षयात्मकः। प्रसीद स्वेच्छया रूपं स्वतेजः शमनं कुरु। नमस्ते ऋक्ष्वरूपाय सामरूपाय ते नमः। यजुःस्वरूपरूपाय साम्नान्धामवते नमः। ज्ञानेकधामभूताय निरधूततमसे नमः। शुद्धज्योतिः स्वरूपाय विशुद्धायामलात्मने। वरिष्ठाय वरेण्याय परस्मै परमात्मने। नमोऽखिलजगद्व्यापी
स्वरूपायात्ममूर्तये इदं स्तोत्रवरं रम्यं श्रोतव्यं श्रद्धया नरेः शिष्यो भूत्वा समाधिस्थो दत्त्वा देयं गुरोरपि न शून्यभूतः श्रोतव्यम् एतत्तु सफलं भवेत् सर्वकारणभूताय निष्ठायै ज्ञानचेतसां नमः सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं तथा दिनकृते नमः शर्वरीहेतवे चैव सन्ध्याज्योत्स्नाकृते नमः त्वं सर्वमेतद् भगवन् जगदुद्भमता त्वया भ्रमत्याविद्धमखिलं ब्रह्माण्डं सचराचरं त्वदंशोभिरिदं स्पृष्टं सर्वं सज्जायते शुचिः क्रियते त्वत्करैः स्पर्शान् जलादीनां पवित्रतां होमदानादिको धर्मो नोपकाराय जायते तावद्यावन्न संयोगी जगदेतत्त्वदंशुभिः ऋचस्ते सकलाहेता यजुषेतानि चान्यतः सकलानि च सामानि निपतन्ति त्वदङ्गतः ऋङ्मयस्त्वं जगन्नाथ त्वमेव च यजुर्मयः यतः साममयश्चैव ततो नाथ त्रयीमयः त्वमेव ब्रह्मणो रूपं परं चापरमेव च मूर्तामूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः निमेषकाष्ठदिमयः कालरूपः शयात्मकः प्रसीद स्वेच्छया रूपं स्वतेजः शमनं कुरु नमस्ते ऋक्स्वरूपाय सामरूपाय ते नमः यजुःस्वरूपरूपाय साम्नान्धामवते नमः ज्ञानेकधामभूताय निरधूततमसे नमः शुद्धज्योतिः स्वरूपाय विशुद्धायामलात्मने वरिष्ठाय वरेण्याय परस्मै परमात्मने नमोऽखिलजगद्व्यापी स्वरूपायात्ममूर्तये इदं स्तोत्रवरं रम्यं श्रोतव्यं श्रद्धया नरेः शिष्यो भूत्वा समाधिस्थो दत्त्वा देयं गुरोरपि न शून्यभूतः श्रोतव्यम् एतत्तु सफलं भवेत् सर्वकारणभूताय निष्ठायै ज्ञानचेतसां नमः सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं तथा दिनकृते नमः शर्वरीहेतवे चैव सन्ध्याज्योत्स्नाकृते नमः त्वं सर्वमेतद् भगवन् जगदुद्भमता त्वया भ्रमत्याविद्धमखिलं ब्रह्माण्डं सचराचरं त्वदंशोभिरिदं स्पृष्टं सर्वं सज्जायते शुचिः क्रियते त्वत्करैः स्पर्शान् जलादीनां पवित्रतां होमदानादिको धर्मो नोपकाराय जायते तावद्यावन्न संयोगी जगदेतत्त्वदंशुभिः ऋचस्ते सकलाहेता यजुषेतानि चान्यतः सकलानि च सामानि
निपतन्ति त्वदङ्गतः ऋङ्मयस्त्वं जगन्नाथ त्वमेव च यजुर्मयः यतः साममयश्चैव ततो नाथ त्रयीमयः त्वमेव ब्रह्मणो रूपं परं चापरमेव च मूर्तामूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः निमेषकाष्ठदिमयः कालरूपः क्षयात्मकः प्रसीद स्वेच्छया रूपं स्वतेजः शमनं कुरु नमस्ते ऋक्ष्वरूपाय सामरूपाय ते नमः यजुःस्वरूपरूपाय साम्नान्धामवते नमः ज्ञानेकधामभूताय निरधूततमसे नमः शुद्धज्योतिः स्वरूपाय विशुद्धायामलात्मने वरिष्ठाय वरेण्याय परस्मै परमात्मने नमोऽखिलजगद्व्यापी स्वरूपायात्ममूर्तये इदं स्तोत्रवरं रम्यं श्रोतव्यं श्रद्धया नरेः शिष्यो भूत्वा समाधिस्थो दत्त्वा देयं गुरोरपि न शून्यभूतः श्रोतव्यम् एतत्तु सफलं भवेत् सर्वकारणभूताय निष्ठायै ज्ञानचेतसां नमः सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं तथा दिनकृते नमः शर्वरीहेतवे चैव सन्ध्याज्योत्स्नाकृते नमः त्वं सर्वमेतद् भगवन् जगदुद्भमता त्वया भ्रमत्याविद्धमखिलं ब्रह्माण्डं सचराचरं त्वदंशोभिरिदं स्पृष्टं सर्वं सज्जायते शुचिः क्रियते त्वत्करेः स्पर्शान् जलादीनां पवित्रतां होमदानादिको धर्मो नोपकाराय जायते तावद्यावन्न संयोगी जगदेतत्त्वदंशुभिः ऋचस्ते सकलाहेता यजुंषेतानि चान्यतः सकलानि च सामानि निपतन्ति त्वदङ्गतः ऋङ्मयस्त्वं जगन्नाथ त्वमेव च यजुर्मयः यतः साममयश्चैव ततो नाथ त्रयीमयः त्वमेव ब्रह्मणो रूपं परं चापरमेव च मूर्तामूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः निमेषकाष्ठदिमयः कालरूपः क्षयात्मकः प्रसीद स्वेच्छया रूपं स्वतेजः शमनं कुरु नमस्ते ऋक्ष्वरूपाय सामरूपाय ते नमः यजुःस्वरूपरूपाय साम्नान्धामवते नमः ज्ञानेकधामभूताय निरधूततमसे नमः शुद्धज्योतिः स्वरूपाय विशुद्धायामलात्मने वरिष्ठाय वरेण्याय परस्मै परमात्मने नमोऽखिलजगद्व्यापी स्वरूपायात्ममूर्तये इदं स्तोत्रवरं रम्यं श्रोतव्यं श्रद्धया नरेः शिष्यो भूत्वा समाधिस्थो दत्त्वा देयं गुरोरपि न शून्यभूतः श्रोतव्यम्
एतत्तु सफलं भवेत् सर्वकारणभूताय निष्ठायै ज्ञानचेतसां नमः सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं तथा दिनकृते नमः शर्वरीहे तवे चैव सन्ध्याज्योत्स्नाकृते नमः त्वं सर्वमेतद् भगवन् जगदुद्भमता त्वया भ्रमत्याविद्धमखिलं ब्रह्माण्डं सचराचरं त्वदंशोभिरिदं स्पृष्टं सर्वं सज्जायते शुचिः क्रियते त्वत्करैः स्पर्शान् जलादीनां पवित्रतां होमदानादिको धर्मो नोपकाराय जायते तावद्यावन्न संयोगी जगदेतत्त्वदंशुभिः ऋचस्ते सकलाहेता यजुंषेतानि चान्यतः सकलानि च सामानि निपतन्ति त्वदङ्गतः ऋङ्मयस्त्वं जगन्नाथ त्वमेव च यजुर्मयः यतः साममयश्चैव ततो नाथ त्रयीमयः त्वमेव ब्रह्मणो रूपं परं चापरमेव च मूर्तामूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः निमेषकाष्ठदिमयः कालरूपः शयात्मकः प्रसीद स्वेच्छया रूपं स्वतेजः शमनं कुरु नमस्ते ऋक्ष्वरूपाय सामरूपाय ते नमः यजुःस्वरूपरूपाय साम्नान्धामवते नमः ज्ञानेकधामभूताय निरधूततमसे नमः शुद्धज्योतिः स्वरूपाय विशुद्धायामलात्मने वरिष्ठाय वरेण्याय परस्मै परमात्मने नमोऽखिलजगद्व्यापी स्वरूपायात्ममूर्तये इदं स्तोत्रवरं रम्यं श्रोतव्यं श्रद्धया नरेः शिष्यो भूत्वा समाधिस्थो दत्त्वा देयं गुरोरपि न शून्यभूतः श्रोतव्यम् एतत्तु सफलं भवेत् सर्वकारणभूताय निष्ठायै ज्ञानचेतसां नमः सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं तथा दिनकृते नमः शर्वरीहे तवे चैव सन्ध्याज्योत्स्नाकृते नमः त्वं सर्वमेतद् भगवन् जगदुद्भमता त्वया भ्रमत्याविद्धमखिलं ब्रह्माण्डं सचराचरं त्वदंशोभिरिदं स्पृष्टं सर्वं सज्जायते शुचिः क्रियते त्वत्करैः स्पर्शान् जलादीनां पवित्रतां होमदानादिको धर्मो नोपकाराय जायते तावद्यावन्न संयोगी जगदेतत्त्वदंशुभिः ऋचस्ते सकलाहेता यजुंषेतानि चान्यतः सकलानि च सामानि निपतन्ति त्वदङ्गतः ऋङ्मयस्त्वं जगन्नाथ त्वमेव च यजुर्मयः यतः साममयश्चैव ततो नाथ त्रयीमयः त्वमेव ब्रह्मणो रूपं
परञ्चापरमेव च मूर्तामूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः निमेषकाष्ठदिमयः कालरूपः क्षयात्मकः प्रसीद स्वेच्छया रूपं स्वतेजः शमनं कुरु। नमस्ते ऋक्स्वरूपाय सामरूपाय ते नमः यजुःस्वरूपरूपाय साम्नान्धामवते नमः ज्ञानेकधामभूताय निरधूततमसे नमः शुद्धज्योतिः स्वरूपाय विशुद्धायामलात्मने वरिष्ठाय वरेण्याय परस्मै परमात्मने नमोऽखिलजगद्व्यापी स्वरूपायात्ममूर्तये इदं स्तोत्रवरं रम्यं श्रोतव्यं श्रद्धया नरेः शिष्यो भूत्वा समाधिस्थो दत्त्वा देयं गुरोरपि न शून्यभूतः श्रोतव्यम् एतत्तु सफलं भवेत् सर्वकारणभूताय निष्ठायै ज्ञानचेतसां नमः सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं तथा दिनकृते नमः शर्वरीहे तवे चैव सन्ध्याज्योत्स्नाकृते नमः त्वं सर्वमेतद् भगवन् जगदुद्भमता त्वया भ्रमत्याविद्धमखिलं ब्रह्माण्डं सचराचरं त्वदंशोभिरिदं स्पृष्टं सर्वं सज्जायते शुचिः क्रियते त्वत्करैः स्पर्शान् जलादीनां पवित्रतां होमदानादिको धर्मो नोपकाराय जायते तावद्यावन्न संयोगी जगदेतत्त्वदंशुभिः ऋचस्ते सकलाहेता यजुंषेतानि चान्यतः सकलानि च सामानि निपतन्ति त्वदङ्गतः ऋङ्मयस्त्वं जगन्नाथ त्वमेव च यजुर्मयः यतः साममयश्चैव ततो नाथ त्रयीमयः त्वमेव ब्रह्मणो रूपं परञ्चापरमेव च मूर्तामूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः निमेषकाष्ठदिमयः कालरूपः क्षयात्मकः प्रसीद स्वेच्छया रूपं स्वतेजः शमनं कुरु। नमस्ते ऋक्स्वरूपाय सामरूपाय ते नमः यजुःस्वरूपरूपाय साम्नान्धामवते नमः ज्ञानेकधामभूताय निरधूततमसे नमः शुद्धज्योतिः स्वरूपाय विशुद्धायामलात्मने वरिष्ठाय वरेण्याय परस्मै परमात्मने नमोऽखिलजगद्व्यापी स्वरूपायात्ममूर्तये इदं स्तोत्रवरं रम्यं श्रोतव्यं श्रद्धया नरेः शिष्यो भूत्वा समाधिस्थो दत्त्वा देयं गुरोरपि न शून्यभूतः श्रोतव्यम् एतत्तु सफलं भवेत् सर्वकारणभूताय निष्ठायै ज्ञानचेतसां नमः सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं
तथा दिनकृते नमः। शर्वरीहे तवे चैव सन्ध्या ज्योत्स्ना कृते नमः। त्वं सर्वमेतद् भगवन् जगदुद्भमता त्वया भ्रमत्याविद्धमखिलं ब्रह्माण्डं सचराचरं त्वदंशोभिरिदं स्पृष्टं सर्वं सज्जायते शुचिः क्रियते त्वत्करैः स्पर्शान् जलादीनां पवित्रतां होमदानादिको धर्मो नोपकाराय जायते तावद्यावन्न संयोगी जगदेतत्त्वदंशुभिः ऋचस्ते सकलाहेता यजुंषेतानि चान्यतः सकलानि च सामानि निपतन्ति त्वदङ्गतः ऋङ्मयस्त्वं जगन्नाथ त्वमेव च यजुर्मयः यतः साममयश्चैव ततो नाथ त्रयीमयः त्वमेव ब्रह्मणो रूपं परं चापरमेव च मूर्तामूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः निमेषकाष्ठदिमयः कालरूपः शयात्मकः प्रसीद स्वेच्छया रूपं स्वतेजः शमनं कुरु। नमस्ते ऋक्स्वरूपाय सामरूपाय ते नमः। यजुःस्वरूपरूपाय साम्नान्धामवते नमः। ज्ञानेकधामभूताय निर्धूततमसे नमः। शुद्धज्योतिः स्वरूपाय विशुद्धायामलात्मने वरिष्ठाय वरेण्याय परस्मै परमात्मने नमोऽखिलजगद्व्यापी स्वरूपायात्ममूर्तये। इदं स्तोत्रवरं रम्यं श्रोतव्यं श्रद्धया नरेः शिष्यो भूत्वा समाधिस्थो दत्त्वा देयं गुरोरपि न शून्यभूतः श्रोतव्यम् एतत्तु सफलं भवेत् सर्वकारणभूताय निष्ठायै ज्ञानचेतसां नमः। सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं तथा दिनकृते नमः। शर्वरीहे तवे चैव सन्ध्या ज्योत्स्ना कृते नमः। त्वं सर्वमेतद् भगवन् जगदुद्भमता त्वया भ्रमत्याविद्धमखिलं ब्रह्माण्डं सचराचरं त्वदंशोभिरिदं स्पृष्टं सर्वं सज्जायते शुचिः क्रियते त्वत्करैः स्पर्शान् जलादीनां पवित्रतां होमदानादिको धर्मो नोपकाराय जायते तावद्यावन्न संयोगी जगदेतत्त्वदंशुभिः ऋचस्ते सकलाहेता यजुंषेतानि चान्यतः सकलानि च सामानि निपतन्ति त्वदङ्गतः ऋङ्मयस्त्वं जगन्नाथ त्वमेव च यजुर्मयः यतः साममयश्चैव ततो नाथ त्रयीमयः त्वमेव ब्रह्मणो रूपं परं चापरमेव च मूर्तामूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः निमेषकाष्ठदिमयः कालरूपः शयात्मकः प्रसीद स्वेच्छया रूपं स्वतेजः शमनं कुरु।
नमस्ते ऋक्स्वरूपाय सामरूपाय ते नमः यजुःस्वरूपरूपाय साम्नान्धामवते नमः ज्ञानेकधामभूताय निर्धूततमसे नमः शुद्धज्योतिः स्वरूपाय विशुद्धायामलात्मने वरिष्ठाय वरेण्याय परस्मै परमात्मने नमोऽखिलजगद्व्यापी स्वरूपायात्ममूर्तये इदं स्तोत्रवरं रम्यं श्रोतव्यं श्रद्धया नरेः शिष्यो भूत्वा समाधिस्थो दत्त्वा देयं गुरोरपि न शून्यभूतः श्रोतव्यम् एतत्तु सफलं भवेत् सर्वकारणभूताय निष्ठायै ज्ञानचेतसां नमः सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं तथा दिनकृते नमः शर्वरीहेतवे चैव सन्ध्याज्योत्स्नाकृते नमः त्वं सर्वमेतद्भगवन् जगदुद्भमता त्वया भ्रमत्याविद्धमखिलं ब्रह्माण्डं सचराचरं त्वदंशोभिरिदं स्पृष्टं सर्वं सज्जायते शुचिः क्रियते त्वत्करैः स्पर्शान् जलादीनां पवित्रतां होमदानादिको धर्मो नोपकाराय जायते तावद्यावन्न संयोगी जगदेतत्त्वदंशुभिः ऋचस्ते सकलाहेता यजुंषेतानि चान्यतः सकलानि च सामानि निपतन्ति त्वदङ्गतः ऋङ्मयस्त्वं जगन्नाथ त्वमेव च यजुर्मयः यतः साममयश्चैव ततो नाथ त्रयीमयः त्वमेव ब्रह्मणो रूपं परं चापरमेव च मूर्तामूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः निमेषकाष्ठदिमयः कालरूपः शयात्मकः प्रसीद स्वेच्छया रूपं स्वतेजः शमनं कुरु नमस्ते ऋक्स्वरूपाय सामरूपाय ते नमः यजुःस्वरूपरूपाय साम्नान्धामवते नमः ज्ञानेकधामभूताय निर्धूततमसे नमः शुद्धज्योतिः स्वरूपाय विशुद्धायामलात्मने वरिष्ठाय वरेण्याय परस्मै परमात्मने नमोऽखिलजगद्व्यापी स्वरूपायात्ममूर्तये इदं स्तोत्रवरं रम्यं श्रोतव्यं श्रद्धया नरेः शिष्यो भूत्वा समाधिस्थो दत्त्वा देयं गुरोरपि न शून्यभूतः श्रोतव्यम् एतत्तु सफलं भवेत् सर्वकारणभूताय निष्ठायै ज्ञानचेतसां नमः सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं तथा दिनकृते नमः शर्वरीहेतवे चैव सन्ध्याज्योत्स्नाकृते नमः त्वं सर्वमेतद्भगवन् जगदुद्भमता त्वया भ्रमत्याविद्धमखिलं ब्रह्माण्डं सचराचरं
त्वदंशोभिरिदं स्पृष्टं सर्वं सज्जायते शुचिः क्रियते त्वत्करैः स्पर्शान् जलादीनां पवित्रता होमदानादिको धर्मो नोपकाराय जायते तावद्यावन्न संयोगी जगदे तत्त्वदंशुभिः ऋचस्ते सकलाहेता यजुंशेतानि चान्यतः सकलानि च सामानि निपतन्ति त्वदङ्गतः ऋङ्मयस्त्वं जगन्नाथ त्वमेव च यजुर्मयः यतः साममयश्चैव ततो नाथ त्रयीमयः त्वमेव ब्रह्मणो रूपं परं चापरमेव च मूर्तामूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः निमेषकाष्ठदिमयः कालरूपः शयात्मकः प्रसीद स्वेच्छया रूपं स्वतेजः शमनं कुरु नमस्ते ऋक्स्वरूपाय सामरूपाय ते नमः यजुःस्वरूपरूपाय साम्नान्धामवते नमः ज्ञानेकधामभूताय निरधूततमसे नमः शुद्धज्योतिः स्वरूपाय विशुद्धायामलात्मने वरिष्ठाय वरेण्याय परस्मै परमात्मने नमोऽखिलजगद्व्यापी स्वरूपायात्ममूर्तये इदं स्तोत्रवरं रम्यं श्रोतव्यं श्रद्धया नरेः शिष्यो भूत्वा समाधिस्थो दत्त्वा देयं गुरोरपि न शून्यभूतः श्रोतव्यम् एतत्तु सफलं भवेत् सर्वकारणभूताय निष्ठायै ज्ञानचेतसां नमः सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं तथा दिनकृते नमः शर्वरीहेतवे चैव सन्ध्याज्योत्स्नाकृते नमः त्वं सर्वमेतद्भगवन् जगदुद्भमता त्वया भ्रमत्याविद्धमखिलं ब्रह्माण्डं सचराचरं त्वदंशोभिरिदं स्पृष्टं सर्वं सज्जायते शुचिः क्रियते त्वत्करैः स्पर्शान् जलादीनां पवित्रता होमदानादिको धर्मो नोपकाराय जायते तावद्यावन्न संयोगी जगदे तत्त्वदंशुभिः ऋचस्ते सकलाहेता यजुंशेतानि चान्यतः सकलानि च सामानि निपतन्ति त्वदङ्गतः ऋङ्मयस्त्वं जगन्नाथ त्वमेव च यजुर्मयः यतः साममयश्चैव ततो नाथ त्रयीमयः त्वमेव ब्रह्मणो रूपं परं चापरमेव च मूर्तामूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः निमेषकाष्ठदिमयः कालरूपः शयात्मकः प्रसीद स्वेच्छया रूपं स्वतेजः शमनं कुरु नमस्ते ऋक्स्वरूपाय सामरूपाय ते नमः यजुःस्वरूपरूपाय साम्नान्धामवते नमः ज्ञानेकधामभूताय निरधूततमसे नमः
शुद्धज्योतिः स्वरूपाय विशुद्धायामलात्मने वरिष्ठाय वरेण्याय परस्मै परमात्मने नमोऽखिलजगद्व्यापी स्वरूपायात्ममूर्तये इदं स्तोत्रवरं रम्यं श्रोतव्यं श्रद्धया नरेः शिष्यो भूत्वा समाधिस्थो दत्त्वा देयं गुरोरपि न शून्यभूतः श्रोतव्यम् एतत्तु सफलं भवेत् सर्वकारणभूताय निष्ठायै ज्ञानचेतसां नमः सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं तथा दिनकृते नमः शर्वरीहेतवे चैव सन्ध्याज्योत्स्नाकृते नमः त्वं सर्वमेतद्भगवन् जगदुद्भमता त्वया भ्रमत्याविद्धमखिलं ब्रह्माण्डं सचराचरं त्वदंशोभिरिदं स्पृष्टं सर्वं सज्जायते शुचिः क्रियते त्वत्करैः स्पर्शान् जलादीनां पवित्रतां होमदानादिको धर्मो नोपकाराय जायते तावद्यावन्न संयोगी जगदेतत्त्वदंशुभिः ऋचस्ते सकलाहेता यजुषेतानि चान्यतः सकलानि च सामानि निपतन्ति त्वदङ्गतः ऋङ्मयस्त्वं जगन्नाथ त्वमेव च यजुर्मयः यतः साममयश्चैव ततो नाथ त्रयीमयः त्वमेव ब्रह्मणो रूपं परं चापरमेव च मूर्तामूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः निमेषकाष्ठदिमयः कालरूपः शयात्मकः प्रसीद स्वेच्छया रूपं स्वतेजः शमनं कुरु नमस्ते ऋक्स्वरूपाय सामरूपाय ते नमः यजुःस्वरूपरूपाय साम्नान्धामवते नमः ज्ञानेकधामभूताय निर्धूततमसे नमः शुद्धज्योतिः स्वरूपाय विशुद्धायामलात्मने वरिष्ठाय वरेण्याय परस्मै परमात्मने नमोऽखिलजगद्व्यापी स्वरूपायात्ममूर्तये इदं स्तोत्रवरं रम्यं श्रोतव्यं श्रद्धया नरेः शिष्यो भूत्वा समाधिस्थो दत्त्वा देयं गुरोरपि न शून्यभूतः श्रोतव्यम् एतत्तु सफलं भवेत् सर्वकारणभूताय निष्ठायै ज्ञानचेतसां नमः सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं तथा दिनकृते नमः शर्वरीहेतवे चैव सन्ध्याज्योत्स्नाकृते नमः त्वं सर्वमेतद्भगवन् जगदुद्भमता त्वया भ्रमत्याविद्धमखिलं ब्रह्माण्डं सचराचरं त्वदंशोभिरिदं स्पृष्टं सर्वं सज्जायते शुचिः क्रियते त्वत्करैः स्पर्शान् जलादीनां पवित्रतां होमदानादिको धर्मो
नोपकाराय जायते तावद्यावन्न संयोगी जगदेतत्त्वदंशुभिः ऋचस्ते सकलाहेता यजुषेतानि चान्यतः सकलानि च सामानि निपतन्ति त्वदङ्गतः ऋङ्मयस्त्वं जगन्नाथ त्वमेव च यजुर्मयः यतः साममयश्चैव ततो नाथ त्रयीमयः त्वमेव ब्रह्मणो रूपं परं चापरमेव च मूर्तामूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः निमेषकाष्ठदिमयः कालरूपः शयात्मकः प्रसीद स्वेच्छया रूपं स्वतेजः शमनं कुरु।